ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अव्ययीभावप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे तत्र अव्ययं विभक्तिसमीपसमृद्धिर्थाभावाद्यया सम्प्रतिशब्दप्रादुर्भावपश्चाद्यथानुपूर्वे यौगपद्यसादृशसम्पत्तिसाकल्यान्तवचनेषु इति सूत्रगतः विचारः कश्चन अस्माभिः कृतः। तत्र तदेव नाम प्रकृते विभक्त्यादिषु अर्थेषु उदाहरणानि दृष्टानि। तत्र विशिष्य आदौ तु नाव्ययीभावादतों तु पञ्चम्याः इत्यस्यापि सूत्रस्य अर्थः अस्माभिः दृष्टः। अनन्तात् अव्ययीभावात् सुपो न लुक् तस्य पञ्चमीं विना अमादेशश्च स्यात् दिशयोर्मध्ये अपदिशम् इति उदाहरणं पठितं। तत्र अपदिशमिति प्रयोगः भवति इत्येतदर्थं क्लीवाव्ययं त्वपदिशं दिशोर्मध्ये विदिक् स्त्रियाम् इति तत्र अस्माभिः पठितं। अमरकोशे अपि इदम् उदाहृतं दृश्यते इति। तदनन्तरम् इदं कार्यं तृतीयासप्तम्योः बहुलं भवति इति अपि पठितम्। अदन्तात् अव्ययीभावात् तृतीयासप्तम्योर्बहुलमम्भावः स्यात् इति अर्थः दृष्टः। अपदिशम् अपदिशेन अपदिशम् अपदिशे इति इमानि उदाहरणानि दृष्टानि। तत्र विशिष्य कश्चन सिद्धान्तः दृष्टः यत् बहुलग्रहणात् सुमद्रम् उन्मत्तगङ्गम् इत्यादौ सप्तम्याः नित्यम् अम्भावः इति। ततः अव्ययं विभक्ति इत्यत्र द्वितीयं यत् सूत्रं भवति विभक्तिसमीपसमृद्धि इत्यादि, तस्य सूत्रस्य अर्थः अपि मूले उक्तः। विभक्त्यर्थादिषु वर्तमानम् अव्ययं सुबन्तेन सह समस्यते, सः अव्ययीभावः भवति इत्युक्तम्। ततः विभक्तौ तावत् हरौ इति अधिहरि नाम विभक्त्यर्थे अस्माभिः अधिहरि इति रूपं साधितं। तत्र उक्तं यत् सप्तम्यर्थस्य एव अत्र द्योतकः अधिः इति भवति। ततः अनन्तरं तत्र हरि ङि अधि इति लौकिकविग्रहवाक्यं दृष्टं। तत्र सिद्धान्तः अपि कश्चन पठितः यत् अत्र निपातेन अभिहिते अपि अधिकरणे वचनसामर्थ्यात् सप्तमी विभक्तिः भवति इति। तदनन्तरम् अव्ययीभावश्च इति सूत्रं पठितम्। अयं नपुंसकं स्यात् इति तत्र उक्तं। ह्रस्वो नपुंसके प्रातिपदिकस्य गोपयति इति गाः पाति इति वा गोपाः तस्मिन् अधिगोपं नाम अत्र ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वः भवति। अतः गो अधिगोपा इति तत्र गोस्त्रियोरुपसर्जनस्य इत्यस्य प्रवृत्तिः न भवति, अतः अस्य नपुंसकसंज्ञा कृता ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वः यथा स्यात् तदर्थम्। तदनन्तरं सामीप्यार्थे कृष्णस्य समीपम् उपकृष्णम् इति उदाहरणं पठितं। सिद्धान्तः कश्चन पठितः यत् समयाग्रामं निकषालङ्काम् आराधनादित्यत्र तु नाव्ययीभावः अविदः परितः समया निकषाः प्रतियोगेऽपि इति तत्र अन्याराजर्थे दिक्शब्दानां चतुर्विधा जाहि युक्ते इति च द्वितीयापञ्चम्योः विधानसामर्थ्यात् अन्यथा विधानानर्थक्यं स्यात् इति तत्र पठितं। ततः मद्राणां समृद्धिः सम्मद्रम् इति उदाहरणम् अस्माभिः पठितं। वृद्धेः अपि तत्र किञ्चन उदाहरणम् अस्माभिः दृष्टं। यवनानां वृद्धिः दुर्यवनं, तत्र वृद्धिः इत्यस्य अर्थः उक्तः विगता वृद्धिः वृद्धिः इति।
तदनन्तरं मक्षिकाणाम् अभावः निर्मक्षिकं, हिमस्य अत्ययः अतिहिमम्, अत्ययो ध्वंसः, निद्रा सम्प्रति न युज्यते इति अतिनिद्रम्। हरिशब्दस्य प्रकाशः इति हरि। सम्यक्। ततः विष्णोः पश्चात् अनुविष्णु इति उदाहरणान्तरं द्रष्टव्यं वर्तते। विष्णोः पश्चात् अनुविष्णु इति तु इदानीं पठनीयं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अत्ययो ध्वंस इति अर्थाभावशब्देन अत्यन्ताभाव एव विवक्षितः, तेन पटस्य प्रागभावो निष्पटम् इति न भवति इति भावः। सूत्रे असम्प्रति इत्यस्य सम्प्रति न युज्यते इत्यर्थः। एतर्हि सम्प्रतीदानीम् इत्यमरः। युजिक्रियान्तरभावेण एकार्थिभावान् समासः, एकार्थिभावात् नञ् समासः इत्युक्तं। ततः तदाह निद्रा सम्प्रति न युज्यते इति अतिनिद्रम्। अतीति अव्ययस्य असम्प्रत्यर्थकस्य स्थाने सम्प्रति न युज्यते इति विग्रहवाक्यं ज्ञेयम्। सूत्रे शब्दप्रादुर्भावेत्यनेन शब्दस्य प्रकाशनं विवक्षितं। तदाह हरिशब्दस्य प्रकाशे इति हरि इतीत्यव्ययं शब्दप्रकाशे वर्तते। तस्य हरिशब्देन स्वरूपेण षष्ठ्यन्तेन समास इति भावः इति। एतावत्पर्यन्तः व्याख्यायाः च भागः अस्माभिः गते पाठे पठितः। इति हरि अर्थात् हरिशब्दस्य प्रकाशः, प्रकाशः नाम प्रसिद्धिः। एवं खलु। अयम् अस्मदीये क्रमे अव्ययीभावसमासप्रकरणस्य चतुर्थः पाठः सम्पन्नः। अधुना तावत् अव्ययीभावप्रकरणस्यास्य अस्माकं क्रमे पञ्चमः एषः पाठः आरब्धो भवति। तत्र पञ्चमे अस्मिन् पाठे अव्ययं विभक्तिसमयोसमृद्धि इत्यादि सूत्रस्थः अग्रिमः अर्थः अस्माभिः स्वीक्रियते, पश्चादर्थः। तत्र व्याख्याता इङ्गितं करोति, विष्णोः पश्चादनुविष्णु इति इत्यस्ति। कथयति, अनु इति अव्ययं पश्चादर्थे वर्तते इत्यर्थः। तत्र विष्णोः पश्चात् इति लौकिकविग्रहवाक्यं भवति। विष्णुङस् पश्चात् अनु नैव, विष्णुङस् अनु इति अलौकिकविग्रहवाक्यं भवति। ततः समासविधानं भवति, प्रातिपदिकसंज्ञा भवति, सुब्लुक् भवति, पूर्वनिपातः भवति, अनुविष्णु इति लभ्यते। अव्ययीभावसमासस्यास्य अदन्तत्वं नास्ति, अतः नाव्ययीभावादतों तु पञ्चम्याः इति वा इति तृतीया सप्तम्योर्बहुलम् इति वा अत्र विषयः एव नास्ति। सर्वत्रापि एकविधमेव रूपम् अनुविष्णु इति, तावदेव। सम्यक्। ततः अग्रे उच्यते भाष्येति। किमुक्तं मूले पश्यन्तु। पश्चात् शब्दस्य तु नायं समासः, पश्चात् इति अव्ययं वर्तते खलु। तर्हि पश्चात् इति अर्थः यः अत्र उक्तः, तर्हि किं शब्दोऽपि गृहीतः स्याद् वा इति चेत् तथा न। यद्यपि पश्चात् इति अव्ययमस्ति, अङ्गीकुर्मः, तथापि अयं समासः पश्चात् शब्दस्य न भवति। कुतः न भवति? ततः पश्चात् स्रंस्यते, ध्वंस्यते इति भाष्यप्रयोगात् इति कथयति। अचः व्याख्याता कथयति, अचः परस्मिन् पूर्वविधौ इति सूत्रभाष्ये इत्यर्थः। सम्यक्। ततः पश्चात् इत्यत्र अव्ययीभावे तु पश्चात् शब्दस्य पूर्वनिपातः स्यात् इति भावः। एवं खलु। ततः पश्चात् इति यदि अव्ययीभावः अत्र स्यात् तर्हि पश्चात् शब्दस्य पूर्वनिपातः स्यात्।
अपि च नित्यसमासः एषः वर्तते। परन्तु तत्र समासः न ततः इति भिन्नम् अस्ति, पश्चात् इति भिन्नम् अस्ति। अतः पश्चात् शब्देन समासः न भवति इति भाष्यप्रयोगः एव प्रमाणं भवति। कथयति एतद् भाष्यप्रयोगादेव एतत् सूत्रे तदर्थबोधकपदघटकतया गृहीताव्ययेन तदर्थकेन अयं समासः नेति विज्ञायते इति। नाम यस्मिन् यदर्थवाचकः शब्दः सूत्रे पठितः वर्तते सः शब्दः स्वयमपि समासकोटौ प्रविशेत् इति न भवति इति भाष्यप्रयोगद्वारा इदं ज्ञायते विज्ञायते। सम्यक् कथयति अतएव यथा सादृश्यति सूत्रे सादृश्यसम्पत्ति इति प्राप्नोति इत्येव उक्तं भाष्ये। सूत्रे सादृश्यसम्पत्ति इति प्राप्नोति यथा सादृश्येति सूत्रम् अग्रे पठिष्यते। अत्र सादृश्यसम्पत्ति साकल्यान्तवचनेषु इत्यस्ति खलु। अतः तत्सूत्रे सादृश्यसम्पत्ति इति प्राप्नोति नाम तस्य प्राप्तिः अत्र भवति इति तत्र उक्तम्। अत्रत्यं समग्रं रहस्यं यथा सादृश्य इत्यस्य सूत्रस्य पठनानन्तरं स्फुटतानि यास्यति। अग्रे व्याख्याता कथयति यथा शब्देन तु भवत्येव समासः उत्तरसूत्रारम्भात् खलु। अग्रिमं सूत्रमस्ति यथा सादृश्ये तत्र तु सूत्रारम्भसामर्थ्यात् अयं समासः भवत्येव इति भावः। सम्यक् ततः कथयति सूत्रे यथा शब्देन तदर्थो लक्ष्यते यथार्थे विद्यमानम् अव्ययं समस्यते इति लभ्यते इति अभिप्रेत्याह। इदानीम् अस्तु पश्चात् शब्दविषये यावान् विचारः आसीत् तावान् अत्र सम्पन्नः। अधुना अत्र भिन्नः कश्चन विचारः आरब्धः भवति। सम्यक् भिन्नः नाम भिन्नः अर्थः नाम अग्रिमः यः अर्थः वर्तते तमर्थमादाय अत्र विमर्शः आरब्धः भवति। नाम अग्रिमम् उदाहरणं वयम् अधुना पठन्तः स्मः इत्यर्थः। उच्यते यथार्थे विद्यमानम् अव्ययं समस्यते इति लभ्यते। नाम सूत्रे यथा शब्देन तदर्थो लक्ष्यते एवं खलु। सूत्रे पठिताः शब्दाः ये ते तु साक्षात् न समस्यन्ते इति अधुनैव श्रुतं, परन्तु प्रकृते तत्र यथार्थः यः वर्तते अथवा यः वर्तते अथवा ये प्रकृते यथार्थाः सन्ति ते अत्र लक्ष्यन्ते। ते च चतुर्धः भवन्ति अग्रे वक्ष्यन्ते अचिरेण। कथयति यथार्थे विद्यमानम् अव्ययं समस्यते इति लभ्यते इति अभिप्रेत्य आह योग्यते इति मूले पश्यन्तु। योग्यता वीप्सा पदार्थनिवृत्तिसादृश्यानि यथार्थाः इति एते यथार्थाः वर्तन्ते एवं खलु। तत्रुच्यते अनुरूपमिति। नाम इदानीं चत्वारः यथार्थाः वर्तन्ते। प्रथमः योग्यता, द्वितीयः वीप्सा। वीप्साविषये अस्माभिः लक्षणेथम्भूताख्यानभागवीप्सासु प्रतिपरेणवः इति कारकेषु पठितम्। पदार्थानतिवृत्तिः अस्मिन् विषये अग्रे पठिष्यते वक्ष्यामः। ततः सादृश्यम् इति चतुर्थः यथार्थः भवति। सम्यक्। तर्हि तत्र प्रथमः अर्थः यथा इत्यस्य भवति योग्यता। तदर्थं तत्सम्बद्धम् उदाहरणम् अत्र प्रस्तूयते। अनुरूपं मूले उक्तं खलु रूपस्य योग्यम् इत्यर्थः। एषा वेष्टिः ब्राह्मणस्य अनुरूपं वर्तते। अथवा एषा कन्या अस्माकं वरस्य अनुरूपं वर्तते। नाम रूपस्य योग्यम् अथवा योग्या वा वर्तते इति भावः
कथयति अत्र अनु इति अव्ययं योग्यतायाम् अतः यथार्थे वर्तते इति भावः। अनु अनु इति इत्यस्य अर्थः योग्यता नाम योग्यतार्थे अनु इति प्रयुक्तः वर्तते। योग्यता तु स्वयम् एकः यथार्थः वर्तते, अतः तस्मिन् यथार्थे अनु इति वर्तते इति भावः। समीचीनम्। ततः अग्रे वीप्सा अस्ति, वीप्सार्थः वर्तते। कार्त्स्येन सम्बन्धुम् इच्छा वीप्सा इति पूर्वं पठितं खलु अस्माभिः। कथयति प्रतिशब्दस्य नैव अर्थम् अर्थं प्रति मूले पश्यन्तु, अर्थम् अर्थं प्रति प्रत्यर्थम् इत्यस्ति। कथयति लौकिकविग्रहवाक्यं किं मूले यत् प्रस्तुतं वर्तते अर्थम् अर्थं प्रति, अत्र वीप्सायां द्विर्वचनं कथयति केन नित्यवीप्सयोः, तत्तु अग्रे पठिष्यते द्विरुक्तप्रकरणे। अग्रे कथयति लक्षणेऽर्थं भूताख्यानभागवीप्सासु प्रतिवर्जनवः इति वीप्सायां द्योत्यायां प्रतेः कर्मप्रवचनीयत्वात् तद्योगे द्वितीया, नाम अत्र अर्थम् अर्थं प्रति इत्यत्र द्वितीया कथमस्ति, तत् द्वितीयाविधानम् अस्माभिः यत् पूर्वं पठितं वर्तते तदत्र स्मारितं सम्यक्। ततः कथयति समासे तु द्विर्वचनं न मानव समासेन वीप्सायाः द्योतितत्वात् इति हैवर्ट् इति सूत्रे कैयटः सम्यक्। ततः अग्रे उच्यते प्रतिना तस्य उक्तत्वादिति तु तत्त्वं मानव इत्यस्ति। अग्रे उच्यते ननु अर्थम् अर्थं प्रति इति लौकिकविग्रहप्रदर्शनं न सम्भवति मानव नित्यसमासत्वात्, नित्यसमासः वर्तते। तर्हि अर्थम् अर्थं प्रति लौकिकविग्रहः कथमुच्यते, अर्थम् अर्थं प्रति अस्वपदविग्रहः खलु अत्र, कथं प्रति इति प्रयुज्यते विग्रहवाक्यवेलायां। कथयति प्रतिशब्दस्येति सामर्थ्यादिति मूले पश्यन्तु, प्रतिशब्दस्य वीप्सायां कर्मप्रवचनीयसंज्ञाविधानसामर्थ्यात् तद्योगे द्वितीया गर्भं वाक्यमपि। एषा पङ्क्तिः पूर्णतया स्पष्टा भवितुं शक्यते तदैव यदि तदेव नाम तत्र अस्माभिः लक्षणेऽर्थं भूताख्यानभागवीप्सासु प्रतिपर्यणवः इति सूत्रे प्रतिशब्दयोगे नाम प्रति इत्यस्य कर्मप्रवचनीयत्वविधानं यदि पठितं भवति तर्हि कथयति सामर्थ्यादिति कथयति अव्ययीभावसमासस्य नित्यत्वं तु शेषषष्ठ्यामपि अव्ययीभावे सुब्लुकि समासात् इति मानव अव्ययीभावसमासस्य नित्यत्वस्य तर्हि का गतिः इत्युक्ते तत्तु शेषषष्ठ्यामपि अव्ययीभावे सुब्लुकि समासात् सर्वविभक्तीनाम् अम्भावे तद्विकल्पे च प्रत्यर्थं प्रति अर्थेन इत्यादि सिद्धे द्वितीयाफलकं प्रतेः कर्मप्रवचनीयविधानम् अनर्थकं स्यात् इति भावः। यदि नित्यसमासः एव स्यात् अत्र तर्हि तु तत्र द्वितीयाविधानमेव नाम कर्मप्रवचनीययोगे द्वितीयाविधानम् अत्र प्राप्तं वर्तते। तदर्थं नाम द्वितीया भवति इत्यर्थं कर्मप्रवचनीयसंज्ञा या उक्ता लक्षणेऽर्थं भूताख्यानभागः इत्यादिसूत्रेण तत्र प्रतिग्रहणम् अनर्थकं स्यादिति भावः। अतः पक्षे एवं वाक्यमपि प्रकृतस्थले भवति, अन्यत्र न भवति, प्रकृतस्थले तु भवत्येव इति भावः। कथयति वस्तुतस्तु प्रतिस्थानम् इत्यादौ उपसर्गात् सुनोति सुवति इति षत्वाभावसम्पादनेन कर्मप्रवचनीयत्वं चरितार्थमेव इत्युच्यते। नाम तस्य तु अन्यत्र चारितार्थ्यमस्ति एव भोः। अर्थम् अर्थं प्रति प्रत्यर्थमिति स्वरूपाणाम् एकशेषैकविभक्तौ इति सूत्रे भाष्ये प्रयोगदर्शनातिः वैकल्पिकसमासः इति तत्त्वम्। एतावता याः युक्तयः प्रदर्शिताः ताः वस्तुतः न युज्यन्ते, यतोहि कर्मप्रवचनीयत्वस्य तु चारितार्थ्यम् अथवा प्रयोजनं प्रतिस्थानम् इत्यादौ वर्तते एव। सम्यक्। तत्र
स्वरूपाणामिति सूत्रे भाष्ये तु अर्थं प्रति प्रत्यर्थमिति दृश्यते। अतः भाष्यप्रयोगसामर्थ्यात् प्रकृतस्थले, नान्यत्र अन्येषु अर्थेषु न, प्रकृतस्थले अयं समासः वैकल्पिकः अस्ति इति वा अस्माभिः तत्र बोध्यम्। एवं किल इति कश्चन विशिष्टः सिद्धान्तः अत्र उक्तः। इदानीं तत्र यथा न तत्र यथार्थेषु द्वितीयः अर्थः भवति वीप्सा इति। एवं खलु, वीप्सा नैव प्रथमः अर्थः योग्यता, तस्य अनुरूपमिति उदाहरणं दृष्टं। द्वितीयः अर्थः वीप्सा, तस्य अर्थं प्रति प्रत्यर्थमिति उदाहरणं दृष्टं। तृतीयः अर्थः वर्तते पदार्थानतिवृत्तिः इति। तत्र पदस्य अर्थः पदार्थः, न अतिवृत्तिः अनतिवृत्तिः, पदार्थस्य अनतिवृत्तिः पदार्थानतिवृत्तिः इति इत्थं विग्रहः तत्र भवति। तर्हि तत्र उच्यते शक्तिम् अनतिक्रम्य यथाशक्ति इति उदाह्रियते। शक्तिम् अनतिक्रम्य इति लौकिकविग्रहवाक्यं, शक्ति यथा इति अलौकिकविग्रहवाक्यम्। अन्या सर्वापि प्रक्रिया पूर्ववत्। यथा इति अव्ययं भवति, अतः यथाशक्ति सुबुत्पत्तिः भवति, तस्य तु हल्यादिना लोपः भवति, यथाशक्ति इत्येव तत्र सिद्धं भवति इति भावः। कथयति परावरयोगे च इति क्त्वा प्रत्ययः क्व अनतिक्रम्य इत्यत्र क्त्वास्थाने ल्यप् भवति खलु। परावरत्वं च बौद्धं, बुद्ध्या एव परावरत्वमत्र कल्प्यते। अत्र यथा इति अव्ययं पदार्थानतिक्रमे वर्तते इत्यर्थः। यथा इति अव्ययं पदार्थानतिक्रमार्थे वर्तते इति भावः, अतः तस्य प्रयोगः कृतः। ततः अग्रे उच्यते हरेः सादृश्यं सहरीति वा न वा इत्यस्ति किल। तत्र चतुर्थः यथार्थः सादृश्यं। तर्हि हरेः सादृश्यं सहरि, अत्र सः इति अव्ययं सादृश्ये वर्तते इति भावः इत्यस्ति। वक्ष्यमाणेन इति मूले पश्यन्तु, वक्ष्यमाणेन सहस्य सः अलौकिकविग्रहः कथं भवति। हरि न सः, परन्तु प्रयोगः तु सः हरिः, सः हरि इति न खलु श्रूयते अथवा दृश्यते। मूले प्रयोगः कः दृश्यते, सहरि इति प्रयोगः दृश्यते। समीचीनम्। अतः तत्र सहरि इत्येव भवति। सः स्थाने स इति आदेशः भवति, तद् वक्ष्यते, अचिरेण वक्ष्यते। अव्ययी भावे च काले इति सूत्रमग्रे वक्ष्यते अचिरेण, तेन भवति इति वक्ष्यमाणेन सः। कथयति अव्ययी भावे च काले इत्यनेन इत्यर्थः इति सहरि इति सिद्धम्। अवधानं कर्तव्यं, विशिष्य विग्रहे अवधानं कर्तव्यं। हरेः सादृश्यम् इति सम्यक्। ततः अग्रे उदाह्रियते ज्येष्ठस्य आनुपूर्व्येण इति अनुज्येष्ठं। नाम इदानीं यथार्थाः सम्पन्नाः, इदानीम् आनुपूर्व्यार्थः वर्तते। विभक्त्यादिषु अग्रिमः अर्थः आनुपूर्व्यार्थः वर्तते, अतः तत्र इदमुदाह्रियते ज्येष्ठस्य आनुपूर्व्येण अनुज्येष्ठम् इत्यस्ति। कार्यं कृतमिति शेषः, नाम वाक्यसम्पूर्तिः, नाम अर्थावबोधाय वाक्यं पूरयन् अस्ति ग्रन्थकारः। कार्यं कृतं नाम अनुज्येष्ठं कार्यं कृतं, नाम ज्येष्ठः यथा कार्यं कृतवान्
तद्वत् अहमपि, अथवा ज्येष्ठः कार्यं कुर्वन् गतः अहमपि तदनुकार्यं कुर्वन् गतः गच्छन्नस्मि इति। कार्यं कृतमिति शेषः इत्युच्यते। इति वाक्यं पूर्यते। तर्हि कथं लौकिकविग्रहः कथं ज्येष्ठस्य आनुपूर्वेण इति अश्वपदविग्रहः, ज्येष्ठङस् अनु इति अलौकिकविग्रहः। अनुज्येष्ठ इति भवति। ज्येष्ठशब्दस्य सिद्धिस्तु तद्धितेषु पठिष्यते। कथयति तत्तद्विभक्त्या विग्रहः इति पक्षाभिप्रायेण इदम्। तत्तद्विभक्त्या विग्रहः सम्भवति वा न वा इति पूर्वम् अस्माभिः अपदिश इति प्रयोगसाधनवेलायां पठितं खलु। कथयति पूर्वक्रमेण इत्यनुपूर्वं, नाम इदानीम् आनुपूर्व्य इति शब्दविषये कथयति पूर्वस्य क्रमेण इति अनुपूर्वं। सम्यक्। ततः स्वार्थे नैव ततः स्वार्थे श्ञै अनुपूर्व इति शब्दात् श्ञै सति आनुपूर्व्य इति रूपं सिद्धं भवति। श्ञयः ञित् श्ञञ्ञित् वर्तते, अतः आदिवृद्धिः जायते। आनुपूर्वय यस्य चैतन्येन वकारोत्तरवर्तिनः अकारस्य लोपः भवति। आनुपूर्व्य आनुपूर्व्य आनुपूर्व्यम् इति सिद्धं भवति। सम्यक्। ततः यद्यपि एतत् सूत्रगृहीताव्ययेन समासः न इति अनुपदमेव उक्तं वा न? अस्मिन् सूत्रे यद् अव्ययं भवति तन्न समस्यते, पश्चात् इत्यत्र उक्तं खलु। एवमेव गत उदाहरणेपि सा जिज्ञासा स्यात् यथाशक्ति इत्यत्र। एवमेव प्रकृतेपि सा जिज्ञासा अस्ति एव खलु। अनु इति आनुपूर्वे इति शब्दे अनु इति वर्तते, तर्हि तेन कथं समासः? कथयति तथापि सूत्रगृहीत अनुना अपि अनुज्येष्ठमिति समासः अनुपूर्वेति निर्देशात्। एवं खलु। अनुपूर्व इति निर्देशबलात् इत्थं साध्यते। अनुपूर्व इति शब्दः आनुपूर्व इति शब्दे अस्ति एव, अतः स्वयं सूत्रकारेण अयं समासः कृतः वर्तते। तर्हि वयं कुतो न कर्तुं शक्नुयाम इति अत्रत्यं तत्त्वं वर्तते। सम्यक्। ततः सूत्रे युगपच्छब्दात् स्वार्थे श्ञञ् यौगपद्यशब्दः तत्र अव्ययं विभक्तिवृद्ध्यर्थाभावात्ययासं प्रतिशब्दप्रादुर्भावश्चाद्यथानुपूर्वे यौगपद्यशब्दः वर्तते अग्रे। कथयति युगपच्छब्दात् स्वार्थे श्ञञ् यौगपद्यशब्दः, नाम अग्रिमः अर्थः अधुना चर्च्यते। तद् ध्वनयन्नाः चक्रेण युगपत् इति विग्रहे इति उक्तं खलु मूले। उदाहरणं साधनीयं वर्तते। किं? सचक्रं। तस्य विग्रहः कथं? चक्रेण युगपत् इति लौकिकविग्रहः भवति। अलौकिकविग्रहस्तु चक्रटा सः इति भवति। कथयति युगपत्पर्यायस्य सः शब्दस्य चक्रेण इत्यनेन समासे कृते सति इत्यर्थः। सम्यक्। युगपच्छब्देन तु न समासः, युगपच्छब्देन समासो न भवति। सूत्रे गृहीतत्वादिति भावः, न सूत्रे अयं शब्दः गृहीतः वर्तते, अतः एतेन समासः न भवति इति अत्र प्रतिपाद्यते। सम्यक्। एवं तर्हि प्रकृते नाम लौकिकविग्रहवाक्यम् अलौकिकविग्रहवाक्यं, नाम तत्र चक्रटा सः विभक्तिलोपादिकं समासविधानं विभक्तिलोपादिकं यदि कृतं तर्हि सः चक्रा इति भवति। इदानीं सः स्थाने स इति आदेशः वक्तव्यः, तदर्थमग्रिमं सूत्रम् अत्र वर्तते, तत् पठनीयम्। यद्यपि तत्र सहरि इति रूपस्य साधनवेलायाम् अस्माभिः इदं पूर्वं सूत्रं स्मृतं।
तत्र स्वयं ग्रन्थकारेणापि उद्घोषणा कृता यत् वक्ष्यमाणेन सूत्रेण सः इत्यस्य स्थाने स इति आदेशो भवति इति भावः। सम्यक्, अस्तु, तदिदं सूत्रमधुना अस्माभिः पठ्यते। अव्ययीभावे व्याख्याता इङ्गितं करोति। तत्र मूले अव्ययीभावे च काले इत्यस्ति। अव्ययीभावे इति सप्तम्यन्तं वर्तते। सप्तमी विभक्तेः एकवचनं भवति। च अकाले इति अस्ति। च इति अव्ययपदं भवति, अकाले इति सप्तम्यन्तं भवति। अकाले, न कालः अकालः, तस्मिन् अकाले इति नञ्तत्पुरुषसमासः भवति। सम्यक्। षष्ठमिदं सूत्रं भवति, वयं पश्यन्तः स्मः। तत्र कथयति व्याख्याता, सहस्य स स्यात् इति मूले उक्तं खलु, सहस्य सः स्यात्। ततः उच्यते सहस्य सः संज्ञायाम् इत्यतस्तदनुवृत्तेरिति भावः। सहस्य सः इत्यतः अनुवर्तते, न तु काले इति। एवं खलु, सहस्य सः स्यात् अव्ययीभावे न तु काले इत्युच्यते। सचक्रम् इति उदाह्रियते। ततः पूर्वं किं कथयति, कालवाचके परे सः सहस्य सोनेत्यर्थः। नाम कालवाचकशब्दः यदि परतः वर्तते तर्हि सहस्य स्थाने स इति आदेशो न भवति इत्युच्यते। ततः सचक्रम् इति उदाह्रियते। चक्रेण सह नैव, चक्रेण युगपत् इति लौकिकविग्रहः भवति। चक्रेण युगपत् प्रयुक्तमित्यर्थः। चक्रेण युगपत् इति लौकिकविग्रहः, चक्रटा सह इति अलौकिकविग्रहः भवति। तत्र सः इत्येतस्य स्थाने स इति आदेशः अव्ययीभावे च काले इत्यनेन सूत्रेण भवति। स चक्र। ततः तदेव अव्ययं विभक्ति नैव, नाव्ययीभावात् त्वं तु पञ्चम्याः इति। ततः तृतीयासप्तम्योर्बहुलम् इति च इत्यनयोः द्वयोः तत्र प्रवृत्तिः अत्र ज्ञेया। यतोहि अदन्तः अव्ययीभावः एषः अत्र सिद्धः भवति, सचक्र इति इत्यस्ति। काले तु सः पूर्वाह्णम् इति। अत्र उत्तरपदं पूर्वाह्ण इति कालवाचकं भवति। अतः सः इत्यस्य स्थाने स इति आदेशः न भवति। कथयति समीपादौ अव्ययीभावः क्व सः पूर्वाह्णम् इत्यत्र इति भावः। सूत्रे सादृश्येति स्वार्थे षिञ् अग्रिमः अर्थः कः? सादृश्यम् इत्यर्थः अस्ति अग्रिमः। अतः प्रकृते स्वार्थे षिञ् प्रत्ययः भवति। एवं खलु। तत्र तदेव सदृशः सदृशमेव सादृश्यम्। एवं खलु। कथयति तद्ध्वनयन्नाह सदृशः सख्या ससखी। उदाहरणं खलु, सदृशः सख्या ससखी। कथयति सहेत्यव्ययं सदृशार्थकम् इति यावत् सः इति अव्ययं प्रकृते सदृशार्थकं भवति इति उच्यते। सम्यक्। इदानीम् अत्र जिज्ञासा उत्पन्ना भवति बुद्धौ। का? यत् तत्र सादृश्यम् इति अर्थस्तु यथार्थे अन्तर्भूतः खलु।
चत्वारः यथार्थाः पठिताः, तत्र अन्तिमः अर्थः सादृश्यं। तत्र मूले एव उक्तं खलु, योग्यता वीप्सा पदार्थानतिवृत्तिसादृश्यानि यथार्थाः इत्युक्तं खलु। अतः प्रकृते तत्र सादृश्यं तत्र पूर्वम् उक्तमेव, तर्हि सूत्रे पुनः सादृश्यकथनस्य अपेक्षा का? अथवा अत्र सादृश्यमुक्तं तर्हि यथार्थेषु चतुर्षु सादृश्यस्यापि अन्तर्भावः कर्तव्यः इति न, त्रयः एव अर्थाः तत्र पठनीयाः इति पूर्वपक्षः, अथवा किञ्चन चिन्तनम् अत्र उत्पन्नं भवति खलु। अतः तत्र उच्यते गुणभूतेऽपि मूले अवलोक्यताम्। यथार्थत्वेन एव सिद्धे पुनः सादृश्यग्रहणं गुणभूतेऽपि सादृश्ये यथा स्यात् इत्येवमर्थम्, एवं खलु उच्यते वा न वा? यथार्थत्वेन एव सिद्धे, तत्रैव सादृश्यग्रहणं कृतं, पुनः सूत्रे सादृश्यग्रहणं गुणभूतेऽपि सादृश्ये यथा स्यात्। कः स्यात्? अव्ययीभावसमासः यथा स्यात् तदर्थं। सादृश्यं द्विविधं, मुख्यं सादृश्यं, गौणं सादृश्यं। व्याख्याता कथयति वचनग्रहणसामर्थ्येन अव्ययार्थप्राधान्ये एव समासप्रवृत्तेः गुणीभूतसादृश्ये अप्राप्त्या तद्ग्रहणमिति भावः। हरेः सादृश्यं सहरि इत्यत्र सादृश्यस्य गौणत्वं नाम गुणभूतं सादृश्यं। सदृशः सख्या इत्यत्र नैव, मया विपरीतम् उक्तं खलु, गुणभूतेऽपि सादृश्ये यथा स्यात् इति। आमां, हरेः सादृश्यं सहरि इत्यत्र सादृश्यस्य मुख्यता वर्तते। सदृशः सख्या सखी इत्यत्र सादृश्यस्य गौणत्वं वर्तते। यः सख्या सदृशः वर्तते तस्य तदर्थस्य मुख्यता वर्तते। हरेः सादृश्यं सहरि इत्यत्र सादृश्यस्य स्वस्य मुख्यता वर्तते। एवं खलु? हरेः सादृश्यम् इत्यत्र तु सादृश्यस्य स्वस्य एव मुख्यता वर्तते इति भावः। अतः एतादृशः द्विविधः अर्थः अत्र अस्ति। नाम सादृश्यस्य गौणत्वं तद्वाक्यशक्त्या निर्णेतुं शक्यते। सादृश्यस्य गौणत्वं प्राधान्यं वा तत्र भवति। अतः गुणभूतेऽपि सादृश्ये अव्ययीभावसमासः भवतु, तदर्थं प्रकृते पुनः सूत्रे अपि सादृश्यग्रहणं कृतं वर्तते इति भावः। सम्यक्। ततः क्षत्राणां सम्पत्तिः सक्षत्रम् इति। इदानीम् अग्रिमः अर्थः कः? विभक्तिसमयसमृद्ध्यर्थः, विभक्तिसमयसमृद्धिवृद्ध्यर्थः भावात्यय सम्प्रतिशब्दप्रादुर्भावपश्चात् यथानुकूली यौगपद्ये सादृश्यसम्पत्ति। एवं खलु? तदनन्तरं साकल्यं, तदनन्तरम् अन्तवचनम्, एवं खलु? तर्हि सम्पत्त्यर्थे इदानीम् अग्रिमम् उदाहरणम् आरभ्यते। क्षत्राणां सम्पत्तिः सक्षत्रम् इत्युच्यते। एवं खलु? तत्र उच्यते मूले उदाहरणं क्षत्राणां सम्पत्तिः इति लौकिकविग्रहः वर्तते, तत्र मूले प्रदर्शितं। क्षत्र आं सः, न सः इति वा? एवं क्षत्र आं सः इति अलौकिकविग्रहः। एवं खलु?
यतोहि उदाहरणमस्माभिः साध्यते सक्षत्रम् इति। अतः स इत्यस्य लाभस्तु सः इत्यस्य स्थाने स इति आदेशद्वारा एव लभ्यते। अतः सः इत्येव अत्र ग्राह्यः, सम्पत्त्यर्थकः। अतः क्षत्र आं सः इति अलौकिकविग्रहः। अन्यां प्रक्रियां तु वयं जानीमः एव। व्याख्याता किं कथयति तद् पश्यामः। क्षत्रियाणाम् अनुरूपं कर्म इत्यर्थः किम्? सक्षत्रम् इत्यस्य यदि सः इति अव्ययमत्र सम्पत्तौ वर्तते इति भावः। सम्यक्। सम्पत्तिसमृद्धिशब्दयोः पौनरुक्त्यं परिहरति। सम्पत्ति इत्यस्य भिन्नः अर्थः अत्र वर्तते। सम्पत्तिशब्दस्य समृद्धिशब्दस्य च भिन्नः अर्थः वर्तते। अतः पौनरुक्त्यदोषः नात्र वर्तते। उच्यते ऋद्धेरिति। सम्यक्। तत्र ऋद्धेः मूले अवलोकनं। ऋद्धेः आधिक्यं समृद्धिः, अनुरूपः आत्मभावः सम्पत्तिः। एवम् अनुरूपः आत्मभावस्तु सम्पत्तिरिति भेदः। अयं भेदो भवति इत्युच्यते। एवं खलु अयं भेदः वर्तते। कथयति धनधान्यादेरित्यर्थः। ऋद्धेः आधिक्यं समृद्धिः नाम धनधान्यादेः आधिक्यं समृद्धिः भवति। व्याख्यातः अग्रे कथयति अनुरूप इति। अनुरूपः योग्यः, अनुरूपः नाम योग्यः आत्मभावः, स्वोचितं कर्म इति यावत्। सम्यक् इति अर्थभेदः वर्तते। अतः पौनरुक्तिदोषः, पौनरुक्त्यं नात्र वर्तते इति भावः। ततः इदानीम् अग्रे साकल्यार्थः वर्तते। सूत्रं यदि पश्यामः तर्हि साकल्यार्थे इदानीम् अग्रे उदाहरणं द्रष्टव्यं वर्तते। तत्र कथयति तृणम् अपि अपरित्यज्य सत्तृणमत्ति इति उदाहरणमस्ति मूले। तृणमपि अपरित्यज्य सत्तृणम् अत्ति। परावरयोगे च इति क्त्वा क्व परित्यज्य, अपरित्यज्य न परित्यज्य अपरित्यज्य। अत्र क्त्वा प्रत्ययः भवति समासे नै पूर्वे क्तो लिप् इत्यनेन सूत्रेण तस्य क्त्वः स्थाने ल्यबादेशः भवति इत्यर्थः। सम्यक्। कथयति परावरत्वं बौद्धमेव नाम प्रकृते परत्वम् अपरत्वं च बुद्धिकल्पितं भवति। यथा बुद्धिकल्पितम् अपादानं कस्मिंश्चित् पक्षे अस्माभिः पठितं खलु तद्वदत्रापि। कथयति सः शब्दः अत्र परिवर्जने वर्तते। सः शब्दः परिवर्जनार्थे वर्तते, न तु तृणसहभावेऽपि इति भावः। नन्वेवं सति अपरिवर्जने क्षन्तव्यः। परिवर्जने इति न अपरिवर्जनं नाम अपरित्यागार्थे वर्तते, न तु तृणसहभावे नाम तृणसहभावे अर्थे तु अत्र नास्ति इति अर्थस्पष्टता कृता। एवं खलु। ततः पुनः अत्र कश्चन पक्षः उपस्थाप्यते। कथयति व्याख्याता अग्रे नन्वेवं सति साकल्ये कथमिदम् उदाहरणं स्यात् इत्यत आह साकल्येन इत्यर्थः। तृणमपि अपरित्यज्य अत्ति सतृणम् अत्ति इत्युच्यते। समग्रं खादति, सकलं खादति, न किञ्चिदपि त्यजति इति भावः। कथयति कथयन्नस्ति पात्रे परिविष्टं सकलं भक्षयति इति यावत्। पात्रे यद् वर्तते तत् सर्वमपि खादति। एवं खलु। न त्वत्रेति मूले पश्यन्तु। न तु अत्र तृणभक्षणे तात्पर्यं, तृणभक्षणस्य अप्रसक्तेरिति भावः। तृणं कोऽपि खादति वा न खलु।
तृणभक्षणे तात्पर्यं नास्ति, परन्तु सकलं खादति। साकल्यार्थः अत्र वर्तते। सम्यक् इति अयमर्थः। तर्हि तृणमपि अपरित्यज्य इति लौकिकविग्रहः, अलौकिकविग्रहः तृण सः, अत्र साकल्यार्थे सः इति प्रयुज्य, तस्य अव्ययीभावे चाकारे इत्यनेन स इति आदेशः भवति। अन्या प्रक्रिया सर्वापि पूर्ववत्। अन्त इति मूले पश्यन्तु, अन्ते उदाहरणं वक्ष्यते इति शेषः। नाम अन्ते इति अर्थे उदाहरणं वक्ष्यते इति अत्र भावः। तर्हि सूत्रे अन्तशब्देन अन्तावयवसाहित्यं विवक्षितं। नाम अन्तिमः यः अवयवः तेन सह अथवा तत् साहित्यम् अत्र विवक्षितम् इति अभिप्रेत्य उदाहरति। एवं खलु। अग्निग्रन्थपर्यन्तम् अधीते साग्नि। अग्निशब्देन अग्निचयन प्रतिपादको ग्रन्थः, प्रतिपादको ग्रन्थो विवक्षितः। अग्निग्रन्थप्रतिपादकः नाम अग्निविवेकः यत्र वर्तते, यस्मिन् ग्रन्थे उक्तः वर्तते, एवं खलु। तं ग्रन्थं तद्ग्रन्थसहितम् अग्निग्रन्थपर्यन्तम् अधीते। अग्निग्रन्थस्यापि अध्ययनं करोति। यतः से अध्ययनम् आरब्धं तत आरभ्य अग्निग्रन्थं यावत् अग्निग्रन्थपर्यन्तम् अध्ययनं करोति इति भावः। अतः तत्र अग्निटा सह इति अलौकिकविग्रहः भवति। लौकिकविग्रहस्तु मूले प्रदत्तः एव, अग्निग्रन्थपर्यन्तम् अधीते इति। तेन अन्तावयवेन सहितं ग्रन्थम् इति विग्रहः। वस्तुतः एवं विग्रहः कर्तव्यः इति कथयति। अग्निग्रन्थपर्यन्तम् इति बहुव्रीहिः, नाम अग्निग्रन्थपर्यन्तम् इति बहुव्रीहिः भवति अस्मिन् पदे। ग्रन्थम् इति अन्यपदार्थाध्याहारः। अग्निग्रन्थपर्यन्तं किम् इदं ग्रन्थम् इति। अधीते इति तु न समासप्रविष्टम्, अन्तावयवेन अग्निग्रन्थेन सहितं वेदकल्पसूत्रादिभागम् अधीते इत्यर्थः इति विस्तरेण अर्थः उक्तः। अत्र कृत्स्नस्य अनध्येतव्यत्वात् अग्निग्रन्थपर्यन्ताध्ययने तत्कार्त्स्न्यावगमात् साकल्यात् पृथगुक्तिः इति। कृत्स्नं नाधीते, परन्तु कृत्स्नं नाम समग्रं। कृत्स्नशब्दस्य को अर्थः? समग्रं। तन्नाधीते, परन्तु अग्निग्रन्थपर्यन्तमेव अधीते। यावदध्येतव्यं तावत् समग्रं नाधीते। अतः साकल्यार्थात् पृथक् अयमर्थोऽपि अत्र अन्तर्भूतः कृतः सूत्रकारेण प्रयोगं दृष्ट्वा प्रयोगानुसारम् इति भावः। सम्यक्। ततः अस्मिन् सूत्रे एतावानेव विशेषो भवति। तत्र अधुना अग्रिमं सूत्रं वयं पठामः। अग्रे सूत्रं भवति यथा सादृश्ये इति। तत्र यथा इति अव्ययं भवति, असादृश्ये इति सप्तमीविभक्तेः एकवचनान्तं पदं भवति। व्याख्याता कथयति असादृश्य इति छेदः व्याख्यानात्। नाम यथा सादृश्ये इति नास्ति अत्र, यथा असादृश्ये इति वर्तते। व्याख्यानं च लक्ष्यानुरोधेन क्रियते इति वयं जानीमः। एवं खलु। कथयति असादृश्ये योग्यता वीप्सा पदार्थानतिवृत्तिरूपे वर्तमानं यथा इति अव्ययं समस्यते इत्यर्थकस्य यथार्थत्वादेव सिद्धेः
नियमार्थमिदम् इत्यत आह असादृश्ये एव इति। असादृश्ये एव यथा शब्दः समस्यते इत्युच्यते। यत्र सादृश्यं न भवति तादृशे असादृश्ये एव यथा शब्दः समस्यते इति नियमः क्रियते। वा न वा? यतोहि यथार्थाः पूर्वमुक्ताः खलु। योग्यता वीप्सा पदार्थानतिवृत्तिः। अतः एतद् अर्थत्रये वर्तमानं यथा इति अव्ययं समस्यते इति अर्थस्य नाम अयं यः अर्थः वर्तते सः तु यथार्थत्वादेव सिद्धः भवति। अतः नियमार्थमिदं। कः नियमः? असादृश्ये एव यथा शब्दः समस्यते। सादृश्यं यत्र तत्र यथा शब्दः समासं न प्राप्नोति। अव्ययीभावसमासः तत्र न भवति। असादृश्ये च अस्माभिः पूर्वम् उदाहरणानि दृष्टानि। यथा तत्र यथा तत्र पदार्थान् अतिक्रम्य तत्र यथाशक्ति इति पठितं खलु। यथा वृद्धं यथा चौरम् इत्यादीनि उदाहरणानि, यथोपदृष्टम् इत्यादीनि उदाहरणानि काशिकाग्रन्थे अपि द्रष्टुं शक्यन्ते अस्मिन् सूत्रे। सम्यक्। नियमार्थम् इत्यतः असादृशे इति अस्तु उक्तं पठितं। तर्हि अग्रे उच्यते व्याख्यात्र। ननु प्रकारवचने थाल् इति विहितथाल् प्रत्ययान्तस्य इति जातमस्ति। एकः यकारः इति उपयोजनीयः। प्रत्ययान्तस्य कथं सादृश्यवृत्तिरित्यत आह वा न वा? कथं सादृश्यवृत्तिः प्रकारवचने थाल् इत्यनेन थाल् इति प्रत्ययः विधीयते। तद् अग्रे अस्माभिः पठिष्यते। तस्य सादृश्ये कथं वृत्तिः वर्तनम् इत्यत आह हरेरिति। नाम सादृश्ये कथं प्रयुज्यते? हरेरिति कथयति। यथा हरिः तथा हरः। अत्र सादृश्यम् अस्ति। सादृश्यमस्ति अतः एव अत्र समासः न भवति। यथा हरि इति समासः वक्तुं न शक्यते। यथा हरि तथा हरः इति यथा हरि इति समासः अत्र कर्तुं न शक्यते। कथयति हरेरिति मूले द्रष्टव्यम्। हरेः उपमानत्वं यथा शब्दः द्योतयति प्रकृत उदाहरणे। एवं खलु। कथयति सामान्यस्य भेदकः यः विशेषः सः प्रकारः भवति। प्रकारवचने थाल् इत्यत्र खलु। तस्मिन् प्रकारे थाल् इति प्रकारवचने थाल् नाम तस्मिन् प्रकारे थाल् प्रत्ययः भवति। तस्मिन् प्रकारार्थे थाल् प्रत्ययः भवति इति प्रकारवचने थाल् इत्यस्य अर्थः इत्यस्य सूत्रस्य अयमर्थो भवति। ततश्च यद्विशेषधर्मवान् हरिः तद्विशेषधर्मवान् हरः इति बोधे सति यत्तच्छब्दाभ्यां तयोः प्रकारयोः अभेदावगमात् नाम सादृश्यमस्ति इति भावः, उपमानत्वप्रतीतिरिति भावः। नाम सादृश्यमस्ति इति कृत्वा प्रकृते समासो न भवति। असादृश्ये एव यथा इति समस्यते इति नियमार्थं सूत्रमुक्तं खलु। तेनेति तेन मूले पश्यन्तु। तेनेति तेन सादृश्ये इति वा यथार्थे इति वा प्राप्तं निषिध्यते। पश्यन्तु व्याख्याता किं वदति। प्राप्तम् इत्यत्र अन्वयः। तेन सादृश्ये इति प्राप्तम् अथवा यथार्थे इति वा प्राप्तं निषिध्यते। केन? असादृश्ये इति वचनेन। यच्च यथा सादृश्ये इत्यत्र वर्तते। कथयति सादृश्यार्थकत्वेन इत्यर्थः। एवं खलु। सादृश्ये इति वेति अव्ययं विभक्तिसंयोगसंवृत्ति इति सूत्रगतेन सादृश्यवर्तमानम् अव्ययं समस्यते इत्यंशेन वा यथार्थे विद्यमानम् अव्ययं समस्यते इत्यंशेन वा प्राप्तम् अव्ययीभावसमासकार्यं निषिध्यते इति भावः। भाष्ये तु प्रकारवचने यथा शब्दयोगे सादृश्ये
सादृश्ये इत्यनेनैव प्राप्तिरुक्ता न तु यथार्थत्वेन प्राप्तिरुक्ता। यथा शब्दस्य सूत्रगृहीतत्वेन तद्योगे यथार्थ इत्यप्रवृत्तेः इति तदाशयः इति शब्देन्दुशेखरे विस्तरः। भाष्यस्थः अपि विचारः अत्र कश्चन स्पृष्टः। समीचीनम्। इदानीं तत्र अग्रिमं सूत्रं वयं प्रविशामः। सूत्रम् अस्ति यावदवधारणे इति। सूत्रे द्वे पदे स्तः। यावत् इत्येकम्, अवधारणे इति च अपरम्। तत्र अवधारणे इति अवधारण इति शब्दस्य सप्तम्यन्तं पदं भवति। सम्यक्। सुवामन्त्रिते पराङ्वत्स्वरे इत्यतः सुपु प्राक्कडारा समासः इत्यतः समासः। अव्ययं विभक्तिसमयसंवृद्धि इत्यतः अव्ययं सः सुपा अव्ययी भावः इत्यादयः अधिकाराः अत्र लभ्यन्ते। सम्यक्। तत्र यावन्तः श्लोकास्ता नैव तत्तु उदाहरणं। व्याख्याता सूत्रार्थं कथयन्नस्ति। मूले साक्षात् उदाहरणमेव प्रदत्तं। किं कथयति? इयत्ता परिच्छेदे गम्ये। परिच्छेदे इति तत्र कर्तव्यम्। इयत्ता परिच्छेदे, इयत्ता नाम परिमाणविशेषः। इयत्ता परिच्छेदे गम्ये यावदिति अव्ययं समस्यते। एवं खलु? समर्थेन सुबन्तेन समस्यते, स च अव्ययी भावः भवति इति भावः। सोऽव्ययी भाव इत्यर्थः। सः अव्ययी भावः भवति इत्युच्यते। उदाहरणं यावन्त इति मूले पश्यन्तु। यावन्तः श्लोकास्तावन्तो अच्युतप्रणामाः यावत् श्लोकं प्रणामाः इति उदाहरणं। तत्र अच्युतः नाम ईश्वरः। तत्र यावन्तः श्लोकाः वर्तन्ते यस्मिन् स्तवकविशेषे, स्तोत्रविशेषे, तावन्तः एव प्रणामः। एकं श्लोकं पठति, एकं प्रणामं करोति। अपरं श्लोकं द्वितीयं पठति, द्वितीयं प्रणामं, तृतीयं पठति, तृतीयं प्रणामं करोति, चतुर्थं पठति, चतुर्थं प्रणामं करोति। एवं रीत्या तर्हि यावन्तोपि श्लोकाः तस्मिन् स्तोत्रे वा ग्रन्थे वा वर्तन्ते तावतः प्रणामान् करोति इति भावः। अतः यावत् श्लोकम् इति। यावत् इति तत्र समस्यते, समर्थेन समस्यते। अर्थः पठितः खलु। इयत्ता परिच्छेदगमे यावदिति अव्ययं समर्थेन समस्यते। अतः इयत्ता परिच्छेदः कस्य नाम श्लोकमाध्यमेन प्रणामानाम् इयत्ता परिच्छेदः अत्र क्रियमाणः वर्तते। अतः श्लोक इत्यनेन सह अत्र समासः भवति। यावत् श्लोकम् इत्युच्यते इत्यस्ति कश्चन विशेषः। एवं खलु इति अस्ति। काशिकाग्रन्थं यदि पश्यामः तत्र उदाहरणान्तराणि अपि द्रष्टुं शक्यन्ते। यावत् अमत्रं ब्राह्मणानाम् आमन्त्रयस्व नैव एतन्नास्ति। यावदमत्रम् आमाम् इदमेव यावदमत्रम् इत्येव तत्र उदाहरणं दृश्यते। भवतु। अवधारणम् इयत्ता परिच्छेदः इति काशिकायामपि उच्यते। अस्तु, सोऽव्ययीभावः। व्याख्याता कथयति यत्परिमाणे। अस्तु, इतः आरभ्य अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अव्ययीभावप्रकरणस्यास्य अस्माकं क्रमे एषः
पञ्चमः पाठः सम्पन्नतां गतः। अग्रिमे पाठे वयं तदेव यावदवधारणम् इति सूत्रस्थविचारम् अवशिष्टम् आदाय पुनरुपस्थिताः भवामः। नमः सर्वेभ्यः श्रोतृभ्यः।